जायाश्च पौरुकः पाद्यो अस्य विश्वाभूतानि त्रिपाद्रशामृतं दिवे त्रिपादोर्धमुदयतपुरुषः पादोऽस्येह भवत्पुनः ततो विक्वां व्यकर्मा सनानसने अभिततो विराट जायत विराजो यदि पौरुषः स जातो अत्यरिष्यपश्चात् भूमिमतो पुरः तस्मात् जज्ञात् सर्वभूतः संभृतं बृहदाज्यं पशोस्ताचक्रे वायव्या नारायण्या ग्रामश्च तस्मात् जज्ञात् सर्वभूतरिचः सामान्य जगिरे छन्दागुंसि जगिरे तस्मात् जायत तस्मात् अजायन्त एके च भयादतः गावोः जगिरे तस्मात् जाता अजाभयः तं जज्ञं बहरिकि प्रोक्षन् पौरुकं जातमग्रतः तेन देवा अयजन्त साध्यः ऋगयच एतत्पौरुकं व्यततुः कथिता व्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमरोपादा उच्यते ब्रह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ओरो तदस्य यद्वैश्यः पद्भ्यां वंशोद्रो अजायत चन्द्रमा मनसो जातचक्षसोः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यायासीदन्तरिक्षगं शिष्णोद्योः समर्वतत पद्भ्यां भूमिदृशः श्रोता तथा लोकान् अकल्पयन् चत्पुरुषेण हविषा देवा जज्ञमतन्वता वसन्तो स्यासीद्याजं गृह्मयित्वा शरदभिः सप्तास्यासन् परिधरिश्रेः सप्तशमिदः कृताः देवा जतगन्धनवानाय